अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तनन्दिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः ध्यानम् ॐ खड्गम् चक्रगदेषु चापपरिधान् शूलम् भुशुण्डिम् शिरः शङ्खम् सन्ददतिम् करे स्त्रिनयना सर्वाङ्गभूषाहृता नीलास्माद्युतिमास्य पाददशकाम् सेवे महाकालिकाः यामस्तौ स्वपिते हरौ कमलजौ हन्तुम् मधुम् कैटभम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनो कथ्यतेष्टमः निशामय तदुत्पत्तिम् विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिखेस्तरे पूर्वम् चैत्रवंश समुद्भवः सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रा निभोरसान् बभूवुः शत्रवो भूपः कोला विध्वंसिनस्तदा तस्य तैरभवद् युद्ध मति प्रबलदण्डिनः न्यूनैरपि सतैर्वृद्धे कोलाद्विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलम् चापहृतम् तत्रापि स्वपुरे ततः ततो मृगया व्याजेन ततः स्वम्य स भूपतिः एकाकी हयमारुह्य जगाम गहनम् वनम् स तत्राश्रममद्राक्षित् द्विजवर्यस्य मेधसः प्रशान्तस्वपदाकीर्णम् मुनिशिष्योपशोभितम् तस्थौ किञ्चित् सकालम् च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वे हि पालितम् पूर्वम् मया हीनम् पुरम् हि तत् मद्वृत्तेस्तेरसद्वृत्ते धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ते सदा मदः मम वैरेव संयातः कान्भोगानुपलप्स्यते हे ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवम् त्यज्य कुर्वन्त्यन्त्य बहिभृताम् असम्यक् व्यवशीलैस्ते कुर्वद्भिः सततम् व्ययम् सञ्चितः सोऽति दुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वेश्यमेकम् ददर्श सः स पृष्टस्तेन कस्त्वम्भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वम्
दुर्मना इव लक्ष्यसे इत्याकर्ण वचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच सतम् विश्यः पश्रया वनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योः मुत्पन्नो धनिनां कुले पुत्रधारिनिरस्तश्च धनलोभादसाधुभिः विहीनश्च धनिर्धारिः पुत्रेरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तः चाप्सबन्धुभिः सोऽहं न वेद्मि पुत्राणाम् कुशलाकुशलात्मिकाम् प्रवृत्तिम् स्वजनानाम् च दाराणाम् चात्र संस्थितः किन्नु तेषाम् गृहे क्षेम मक्षेमम् किम् नु साम्प्रतम् कथम् ते किन्नु सद्वृत्ताः दुर्वृत्तः किन्नु मे सुताः राजुवाच हे निरस्तो भवान् लुब्धैः पुत्रधारादिभिर्धनैः येषु किम् भवतः स्नेह मनोबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतम् वचः किम् करोमि न बध्नाति मम निष्ठुरताम् मनः यैः सन्तज्य पितृस्नेहम् धनलुब्धिर्निराकृतः पतिस्वजनहार्दम् च हार्दित्वेष्वेव मे मनः किमेतन्नाभि जानामि जानन्नपि महामति यत्प्रेम प्रवणम् चित्तम् विगुणेष्वपि बन्धुषु तेषाम् कृते मे निःश्वासो दुर्मनस्यम् च जायते करोमि किम् यन्न मनस्ते स्वपि प्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितो विप्र तम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायम् यथार्हम् तेन संविदम् उपविष्टौ कथः कश्चित् चक्रतुर्विश्य पार्थिवौ राजोवाच भगवंस्त्वामहम् प्रष्टो मिच्छाम्येकम् वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय तताम् विना मम त्वम् गतराज्यस्य राज्याङ्गेष्वपि केष्वेपपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयम् च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्जितः स्वजनेन च संत्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहम् च द्वाव्यप्यन्त्यन्तदुःखितौ द्रष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागा यन्मोहोऽज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषेरुवाच नानमस्ते समस्तस्य चन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवम् पृथक् पृथक् दिवन्दः प्राणिनः केचिः रात्रा बन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः नानिनो मनुजः सत्यम् किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षीमृगादयः नानम् च तन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् मनुष्याणाम् च यत्तेषाम्
तुल्यमन्यत्ततो वयो नानेपि सति पश्येतान् पतङ्गच्छावचञ्चुषु कणमोक्षाद्रतान् मोहात् विद्यमानानपि क्षुधा मानुषा मनुजव्याघ्र शाभिलाषः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसार स्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरिश्चेषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वम् जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये सा विद्या परमा मुक्तेर् हेतुभूता सनातनी संसार बंध हेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यं भवा ब्रवीति कथमुत्पन्ना सा कर्मस्याश्च किं द्विज यत्प्रभावाच सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्म विदां वर ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थ माविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याभ्यधिधीयते योगनिद्रां यदा विष्णुर्जगत्येका न वीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातो मधुकैटभौ विष्णुकर्णबलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ स्वनाभे कमले विष्णोः चितो ब्रह्म प्रजापतिः दृष्ट्वा ता वसुरौ चोग्रौ प्रसुप्तं च जनार्दनम् तुष्टाव योगनिद्रां ताः मेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो रतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वशत्कारः स्वरात्मिका सुधात्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्राशिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वय्यैतद्धार्यते विश्वं त्वय्यैतत्सृज्यते जगत् त्वय्यैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विश्विष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी
प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभागिनी कालरात्रिर् महारात्रिर् मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं ह्रीः त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्ति शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण कुशुण्डी परिधायुधा सौम्या सौम्यतरा शेष सौम्ये व्यस्तति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वा किलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वं स्तोतु महेश्वरः विष्णुः शरीरग्रहणः महमीशान एव च कारितास्ते यतो कस्त्वं कस्तोतुं शक्तिमान् भवे सा त्वमित्थं प्रभावेश्वे हृदारे देवि संस्तुता मोह एतौ दुराधर्षा असुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियता वच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषेरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रस्य नासिका बाहू हृदयेभ्यस्तथौ रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः स ददृशे च तौ मधुकैटवो दुरात्माना वतिवीर्य पराक्रमो रोदरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमो समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहु प्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरस्मत्तौ प्रियतामिति केशवम् श्रीभगवानुवाच भवेता मध्य मे तुष्टौ मम वद्याहुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषेरुवाच वञ्चिताभ्यामिति तदा सर्वमायो सर्वमापोमयो भवत् विलोक्यताभ्यां गदितो भगवान् कमले क्षणः आवं जहि न यत्रोर्वी सलिलेन परिप्लुता ऋषेरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः बोलिये श्री नवदुर्गे मातकी जय।